वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वेस्मारं भगारेषु त्रयस्त्रिभुवनेश्वराः देवार्धिसम्पुनां सिद्धि वन्दे सारजनार्दनः वेदः शिव शिवो वेदो वेदध्यायि सदा शिव तस्मात् नित्यप्रयुक्तेन वेद एव सदा पठेत् ॐ हरिः ॐ नो भद्राः क्रतावो यन्तो विश्वातो दवधासो अपरीतास उदभिदः देवानो यथा सदामितब्रोधे असन्नप्रायवो रक्षितारो दिवे दिवे देवानां भद्रासो मातर्रोजो यतां देवानाक्कोरातिरभेनो निवर्ततां देवानाको सख्यामुपासे देमा वयं देवाना